वदन्ति सानोमन्देषु मूर्तिं दुहाना धीरताकस्मान् वसुष्ठदयितो अयं मुहूर्तस्य मुहूर्तोऽस्तु आचम्या वम आचम्या वम केशवाय स्वाहा वम नारायणाय स्वाहा वम माधवाय स्वाहा वम गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सिंहस्थाय नमः वासुदेवाय नमः अर्जुनाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दक्षाय नमः नरसिंहाय नमः अच्युताय नमः निराधराय नमः गोविंदाय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णाय ब्रह्मणे नमो महातिष्ठन्तो भूतपिशाचाः ये देवभारकाः ये तेषाम् अविरोधेन ब्रह्म कर्म समारभे నక్షత్ర మాసం చూసుకొని ఆడవాళ్ళ పక్కగా వేయండి, మగవాళ్ళు ఆడవాళ్ళ పక్కగా వేయండి.